निर्गताः ते प्रावृत्ताः तपो विघ्नकराः असुराः निराशाः कार्यसंसिद्ध्यै तं दृष्ट्वा दृढचेतसं जाते वर्षशते पूर्णे ब्रह्मा लोकपितामहः तत्र आजगाम तरसा हंसारूढः चतुर्मुखः आगत्य तम् उवाच इदं त्वष्ट्रपुत्र सुखी भव त्यक्त्वा ध्यानं वरं ब्रूहि ददामि तव वाञ्छितं तपसा ते अद्य तुष्टो अस्मि त्वां दृष्ट्वा च अतिकर्षितं वरं वरय भद्रं ते मनो अभिलषितं तव। व्यास उवाच वृत्रः तदा अति विशदां पुरतः निशम्य वाचं सुधासमरसां जगत् एककर्तुः सन्त्यज्य योगकलनां सहसा उदतिष्ठत् सञ्जात हर्षनयन अश्रुकलाकलापः पादौ प्रणम्य शिरसा प्रणयात् विधातुः बद्ध अञ्जलिः पुरत एव सम् आससाद प्रोवाच तं सुवरदं तपसा प्रसन्नं प्रेम्णा अति गद्गदगिरा विनयेन नम्रः प्राप्तं मया सकलदेवपदं प्रभो अद्य यद्दर्शनं तव सुदुर्लभम् आशु जातं वाञ्छा अस्ति नाथ मनसि प्रवणे दुरापा तां प्रब्रवीमि कमलासन वेत्सि भावं मृत्युश्च मा भवतु मे किल लोककाष्ठ शुष्क आर्द्र वंशनिचयैः परैश्च शस्त्रैः वृद्धिं प्रयातु मम वीर्यम् अतीव युद्धे यस्मात् भवामि सबलैः अमरैः अजेयः। व्यास उवाच इत्थं सम्प्राप्तितः ब्रह्मा तम् आह प्रहसन्निव उत्तिष्ठ गच्छ भद्रं ते वाञ्छितं सफलं तदा न शुष्केन न च आर्द्रेण न पाषाणेन दारुणा भविष्यति च ते मृत्युः इति सत्यं ब्रवीमि अहम् इति दत्त्वा वरं ब्रह्मा जगाम भुवनं परं वृत्रस्तु तं वरं लब्ध्वा मुदितः स्वगृहं ययौ शशंस पितुः अग्रे तद्वरदानं महामतिः त्वष्टा तु मुदितः प्राप्तं पुत्रं प्राप्तवरं तदा स्वस्ति ते अस्तु महाभाग जहि शक्रं रिपुं मम हत्वा आगच्छ त्रिशिरसः हन्तारं पापसंयुतं भव त्वं 13 अधीशः सम्प्राप्य विजयं रणे मम आदिं छिन्दी विपुलं पुत्रनाश समुद्भवं जीवतः वाक्यकरणात् क्षयाहे भूरिभोजनात् जीवतः वाक्यकरणात् क्षयाहे भूरिभोजनात् गयायां पिण्डदानात् च त्रिभिः पुत्रस्य पुत्रतां तस्मात् पुत्र मम अत्यर्थं दुःखं नाशितुमर्हसि त्रिशिरा मम चित्तात् तु न अपसर्पति कर्हिचित् सुशीलः सत्यवादी च तापसः वेदवित्तमः अपराधं विना तेन निगतः पापबुद्धिना। व्यास उवाच इति तस्य वचः श्रुत्वा वृत्रः परमदुर्जयः रथम् आरुह्य तरसा निर्जगाम पितृगृहात् रणदुन्दुभिर्घोषं शङ्खनादं महाबलं कारयित्वा प्रयाणं च चकार मदगर्वितः निर्ययौ नय संयुक्तः सेवकान् इति संवदन् हत्वा शक्रं ग्रहीष्यामि सुरराज्यम् अकण्टकम् इत्युक्त्वा निर्जगाम आशु स्वसैन्यपरिवारितः महता सैन्यनादेन भीषयन् अमरावतीं तम् आगच्छन्तम् आज्ञाय तुराषाड् अपि सत्वरः सेना उद्योगं भयत्रस्तः कारयामास भारत सर्वान् आहूय तरसा लोकपालान् अरिन्दमः युद्धार्थं प्रेरयन् सर्वान् व्यरोचत महाद्युतिः गृध्रव्यूहं ततः कृत्वा संस्थितः पाकशासनः तत्र आजगाम वेगात्तु वृत्रः परबल अर्दनः देवदानवयोः तावत् सङ्ग्रामः तुमुलः अभवत् वृत्रवासवयोः संख्ये मनसा विजयैषिणोः एवं परस्परं युद्धे सन्दीप्ते भयदे भृशम् आकूतं देवताः प्रापुः दैत्याश्च परमामुदं तोमरैः बिन्दिपालैश्च खड्गैः परशुपट्टिशैः जगृहुः परस्परं देवदैत्याः स्ववर आयुधैः एवं युद्धे वर्तमाने दारुणे लोमहर्षणे शक्रं जग्राह सहसा वृत्रः क्रोधसमन्वितः अपावृत्य मुखे क्षिप्त्वा स्थितः वृत्रः शतक्रतुं मुदितः अभूत् महाराज पूर्ववैरमनुस्मरन् शक्रे ग्रस्ते अथ वृत्रेण सम्भ्रान्ताः निर्जराः तदा चुक्रुषुः परम आर्ताः ते हा शक्र इति मुहुर्मुहुः उपावृतं मुखे शक्रं ज्ञात्वा सर्वे दिवौकसः बृहस्पतिं प्रणम्य ऊचुः दीनाः व्यथितचेतसः किं कर्तव्यं द्विजश्रेष्ठ त्वम् अस्माकं गुरुः परः शक्रः ग्रस्तः तु वृत्रेण रक्षितः देवता अन्तरैः विना शक्रेण किं कुर्मः सर्वे हीनपराक्रमाः अभिचारं
कुरु विभो सत्वरः शक्रमुक्तये। बृहस्पतिरुवाच किं कर्तव्यं सुराः क्षिप्तः मुखमध्ये अस्ति वासवः वृत्रेण उत्सादितः जीवन् अस्ति कोष्ठान्तरे रिपोः। व्यास उवाच देवाः चिन्तातुराः सर्वे तुरासाहं तथा कृतं दृष्ट्वा विमृश्य तरसा चक्रुः यत्नं विमुक्तये। असृजन्त सत्वां जृम्बिकां रिपुनाशिनीं ततो विजृम्भमाणः स व्यावृत आस्यः बभूवः। विजृम्भमाणस्य ततो वृत्रस्य आस्यात् अवापतत्। स्वानि अंगानि अपि संक्षिप्य निष्क्रान्तः बलसूदनः। ततः प्रभृति लोकेषु जृम्बिका प्राणिसंस्थिता। जघृषुश्च सुराः सर्वे शक्रं दृष्ट्वा विनिर्गतं। ततः प्रववृते युद्धं तयोः लोकभयप्रदं वर्षाणाम् अयुतं यावत् दारुणं लोमहर्षणम्। एकतश्च सुराः सर्वे युद्धाय समुपस्थिताः। एकतः बलवान् त्वष्ट्रः सङ्ग्रामे समवर्तत। यदा व्यवर्धत रणे वृत्रः वरं मधावृतः पराजितः तदा शक्रः तेजसा तस्य दर्शितः विव्यते भगवा युद्धे। ततः प्राप्य पराजयं विषादम् अगमद्देवाः दृष्ट्वा शक्रं पराजितं जग्मुः त्यक्त्वा रणं। सर्वे देवाः इन्द्रपुरोगमाः। गृहीतं देवसदनं वृत्रेण आगत्य रमसा। देव उद्यानानि सर्वाणि भुङ्क्ते असौ दानवः बलात्। ऐरावतः अपि दैत्येन गृहीतः असौ गजोत्तमः। विमानानि च सर्वाणि गृहीतानि विशाम्पते। उच्चैश्रवा हयवरः जातः तस्य वशे तदा। कामधेनुः पारिजातः गणश्च अप्सरसां तथा। गृहीतं रत्नमात्रं तु तेन त्वष्ट्रसुतेन। स्थानभ्रष्टाः सुराः सर्वे गिरिदुर्गेषु संस्थिताः। दुःखम् आपुः परिभ्रष्टाः यज्ञभागात् सुरालयात्। वृत्रः सुरपदं प्राप्य बभूव मदगर्वितः। त्वष्टा अतीव सुखं प्राप्य मोमोद सुतसंयुतः। अमन्त्रयन् हितं देवाः मुनिभिः सह भारत। किं कर्तव्यम् इति प्राप्ते विचिन्त्य भयमोहिताः जग्मुः कैलासम् अचलं। सुराः शक्रसमन्विताः महादेवं प्रणम्य ऊचुः प्रह्वाः प्राञ्जलयः भृशं। देवदेव महादेव कृपा सिन्धो महेश्वर रक्ष अस्मान् भयभीतांस्तु वृत्रेण अतिपराजितान्। गृहीतं देवसदनं तेन देव बलीयसा। किं कर्तव्यम् अतः शम्भो ब्रूहि सत्यं शिव अद्यनः। किं कुर्मः क्व च गच्छामः स्थानभ्रष्टाः महेश्वर। दुःखस्य न अधिगच्छामः विनाश उपायम् ईश्वर। साहाय्यं कुरु भूदेश व्यतीताः स्म कृपानिधे। वृत्रं जहि मद उत्सिक्तं वरदान बलात् विभो। शिव उवाच ब्रह्माणं पुरतः कृत्वा वयं सर्वे हरेः क्षयं गत्वा समेत्य तं विष्णुं चिन्तयामः। वद उद्यमं स शक्तः च चलज्ञश्च बलवान् बुद्धिमत्तरः। शरण्यश्च दया अब्धिश्च वासुदेवः जनार्दनः। विनातं देवदेवेशं न अर्थसिद्धिः भविष्यति। तस्मात् तत्र च गन्तव्यं सर्वकार्यार्थसिद्धये। व्यास उवाच इति संचिन्त्य ते सर्वे ब्रह्मा शक्रश्च शङ्करः जग्मुः विष्णोः क्षयं देवाः। शरण्यं भक्तवत्सलं गत्वा विष्णुपदं देवाः तुष्टुवुः परमेश्वरं। हरिं पुरुषसूक्तेन वेदोक्तेन जगद्गुरुं प्रत्यक्षः अभूत् जगन्नाथः। तेषां स कमलापतिः सम्मान्य च सुरान् सर्वान् इति उवाच पुरस्थितः। किम् आगताः स्म लोकेशाः हर ब्रह्म समन्विताः। कारणं कथयध्वं वः सर्वेषां सुरसत्तमाः। व्यास उवाच इति श्रुत्वा हरेः वाक्यं न ऊचुः देवाः रमापतिं। चिन्ताविष्टाः स्थिताः प्रायः सर्वे प्राञ्जलयः तथा। इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्र्यां संहितायां षष्ठस्कन्धे ब्रह्मनेतृत्वे स इन्द्रैः सुरैः विष्णोः शरणगमनवर्णनं नाम चतुर्थोऽध्यायः। सर्वं जगदम्बार्पणमस्तु।